परिषन्मन्त्रै प्रोक्ष्य ओम जौनप्राय परमेश्वरात्मने नमः। ओम याम्नवप्राय पुरुषात्मने नमः। ओम रामनवप्राय विश्वात्मने नमः। ओम वामनवप्राय निवृत्त्यात्मने नमः। ओम लामनवप्राय सर्वात्मने नमः। श्रीमन्त्रेण श्रियमावाह्य ओम श्रीं श्रियै नमः। आगच्छागच्छेत्यावाह्य फड सुदर्शन गायत्र्याभिमन्त्र्या रक्षादेवतायै नमः। प्रणामा स्वागता प्रतिमा स्थापना भूमिकीकरण मुद्रां प्रदर्श्य श्रामिति षडङ्गन्यासं कृत्वा ओम श्रामहृदयाय नमः। श्री स्वाहा श्रोषिखाय वरस्त्रै गवदाय श्रौ नेत्राभ्यां औषधे सहस्राय वद पद्मनेत्रां प्रदर्श्य आवाहयदेवतां नमः। पादयोपाद्यं समर्पयामि। आचमनीयं समर्पयामि। औपचारिकेन स्नानं समर्पयामि। स्नानानन्तरं भागधेयेनैवैनं प्रणयति ब्राह्मणार्षगोत्थरेद ब्राह्मणो सर्वदेवेन देवताभिरुद्धरते यावदेव वै देवतास्ता सर्वा वै ब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कृत्यान्ना श्रीणन्ये देवता एव देवता प्रीणाति पर्याप्त्यानन्तरायाय सर्वस्तवादिरात्र उत्तममहर्भवति सर्वस्याप्यै सर्वस्य नित्ये सर्वमेव वेदात् भवति सर्वं जगति पश्यति पुत्रं पश्यति पौत्रं प्रजया विदिशो योगेन एवं वेद श्रेष्ठानि श्रेष्ठानि द्रव्याणि द्रव्याणि देहि चित्तिं दक्षस्य सुभगत्वमस्मि सुभगत्वमिति सुभगात्वम् अस्मीत्यस्मि वरिष्ठिम् अरिष्टिम् तनूनाम् स्वात्मानम् स्वात्मानम् सुधिरत्वम् सुधिरत्वमन्धात् सुधिरत्वमिति सुधिरात्वम् महते महते सौभागाय सौभागाय सत्यं सत्यं तेषाभ्यां तेषाभ्यां महिमानं महिमानामिन्द्रियम् इंद्रियमिति इंद्रियम् अस्मांसु स्विन्द्रावरुण इंद्रावरुण घृतश्च्युतः घृतश्च्युतस्त्रिभिः घृतश्च्युतरिते घृतश्च्युतः स्त्रिभिः स्वात्तेभिः त्रिभिरिति त्रिभिः स्वात्तेभिरवदम् अवदम् शुभः सुभत्पति पति इति पति एष विस्तवितु विस्तवित् पावते पवते मनीषी मनीषी सोमाः सोमो विश्वस्य विश्वस्य भवानस्य भवानस्य राजा राजेति राजा द्रप्साङ्गे ये रजन् विदधेषु विदधेष्विन्दोः इन्दुर्वि विवारम् वारमव्यम् अव्यम् समया समयाति अतियाति यातीति याति ओम स्वस्ति विनय ओम अनाधृष्टावरस्तादग्नेराधे बच्च आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजां मेदाः सुषदा पश्चाद्देवस्यास विदुराधे पत्ये जक्षरमेधा आश्रोतिरुत्तरतो धातुराधे पत्ये राजस्पोषं मेदाः
विधृतिरुपरिष्टात् बृहस्पतिराधिपत्योजो मेधा विश्वाभ्योमानाष्ट्राभ्यस्पाहि मनोरश्वासे कश्यपस्य त्रिगायुषं जपदग्ने स्त्रिगायुषम् यद्देवानान्त्रिगायुषं तन्मे अस्तु त्रिगायुषम् येन धाता बृहस्पतिरिन्द्रस्य जायुषे पावतु तेन देववामि ब्रह्माणा जीवाता वे जीवानाय दीर्घायुत्वाय बलाय वर्चासे सुप्रजास्त्वाय जासा अथो जीव शरदः शतम् ॐ भवजत भानाद संजोः अग्निस्त्रीणित्रिधातोऽन्याक्षेदविदथा कपिः सत्रे घोरे गादशागो इह यक्षच्च विप्रजच्छदा विप्रोधोतः परिष्कृतः न बन्धा बन्धके सभे इन्द्राभिष्टो दृगम्भिताश्चम्बरस्थलवपुरो नवदिन्दष्टधिष्टल् शतं वर्चनः सहस्रं जजाकगो अथो अप्रत्युदरश्च वीरान् उत भाताभिः च मन्नभेन दभेत्वा जहति पुत्रदेवाः अथ प्रवेत् पुत्रमिन्द्रो हरिश्चल् सखे विष्णो वितरं विक्रमस्व रोचनो रोचभानः शोभनः शोभमानः कल्याणः प्रतिभागनादे दिमः प्राते भागान्नाद हिं धीमाः ओ श्रिये आयुर्विश्वं विश्वमायुरसे महि प्राजान्दाशाराधीनिधे यस्मै शातन्देवे मसातो वयन्ते